ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో మహేంద్రకృత శ్రీ మహాలక్ష్మీ స్తోత్రం. ఓం మహేంద్ర ఉవాచ నమః కమలవాసిన్యై నారాయణ్యై నమో నమః. కృష్ణప్రియాయై సారాయై పద్మాయై చ నమో నమః. పద్మపత్రేక్షణాయై చ పద్మాస్యాయై నమో నమః. పద్మాసనాయై పద్మిన్యై వైష్ణవ్యై చ నమో నమః. సర్వసంపత్స్వరూపాయై సర్వదాత్రై నమో నమః. సుఖదాయై మోక్షదాయై సిద్ధిదాయై నమో నమః. హరిభక్తిప్రదాత్యై చ హర్షదాత్రై నమో నమః. కృష్ణవక్షస్థితాయై చ కృష్ణేశాయై నమో నమః. కృష్ణశోభాస్వరూపాయై రత్నాఢ్యాయై నమో నమః. సంపత్త్యధిష్టాతృదేవ్యై మహాదేవ్యై నమో నమః. సస్యాధిష్టాతృదేవ్యై చ సస్యలక్ష్మై నమో నమః. నమో బుద్ధిస్వరూపాయై బుద్ధిదాయై నమో నమః. వైకుంఠే చ మహాలక్ష్మీర్లక్ష్మీः క్షీరోదసాగరే స్వర్గలక్ష్మీరింద్రగేహే రాజలక్ష్మీర్నృపాలయే గృహలక్ష్మీ చ గృహీణాం గేహే చ గృహదేవతా సురభిः सा గవాం మాతా దక్షిణా యజ్ఞకామిని అదితిర్దేవమాతా త్వం కమలా కమలాలయే స్వాహా త్వం చ హవిర్దానే కవ్యదానే స్వధా స్మృతా త్వం హి విష్ణుస్వరూపా చ సర్వాధార వసుంధర శుద్ధసత్వస్వరూపా త్వం నారాయణపరాయణా క్రోధహింసావర్జితా చ వరదా చ శుభాననా పరమార్థప్రదా త్వం చ హరిదాస్యప్రదా పరా యయా వినా జగత్సర్వం భస్మీభూతమసారకం జీవన్మృతం చ విశ్వం చ శవతుల్యం యయా వినా సర్వేషాం చ పరా త్వాం హి సర్వబాంధవరూపిణి యయా వినా న సంభాష్యో బాంధవైర్బాంధవः సదా त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी स्तनन्धयानां त्वं माता शिशूनां शैशवे यथा तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मे प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यावत्त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरि कीर्तिं देहि धनं देहि पुत्रान् मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं सर्वाधिकारमेवं वै प्रभावां च प्रतापकम् जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इत्युक्त्वा तु महेन्द्रश्च सर्वैः सुरगणैः सह ननाम साश्रुनेत्रोऽयं मूर्ध्ना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्धे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददौ लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्दैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययौ हरेः क्रोडं हृष्टा क्षीरोदशायिनः। ययतुस्तौ स्वस्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद्राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत्सोऽपि कल्पतरुर्नरः 5,00,000 जपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। इति श्रीब्रह्मवैवर्ते महापुराणे द्वितीये प्रकृतिखण्डे नारदनारायणसंवादे 49तमोऽध्याये महेन्द्रकृतश्रीमहालक्ष्मीस्तोत्रं सम्पूर्णम्। ॐ శ్రీమాత్రే నమః. Please subscribe, please like, share, comment. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.